नमस्कार मित्राणि शुभसन्ध्या। मेघदूतस्य चर्चासत्रे अद्य वयं पूर्वमेघस्य द्वितीयं श्लोकं चर्चां कुर्मः। पूर्वं वयं मेघदूतस्य संक्षिप्तपरिचय कथावस्तु पुनश्च प्रथमश्लोकम् आलोचनां कृतवन्तः एव। एतत् सर्वं ये न दृष्टवन्तः उपरि ऐ बटन् मध्ये लिङ्क् अस्ति, तत्र गत्वा भवन्तः द्रष्टुम् अर्हन्ति। मेघदूतम् इति शब्दस्य अत्र अर्थं भवति मेघदूतं यस्मिन् काव्ये तदेव भवति मेघदूतं। मेघ यस्मिन् काव्ये दूतम् अस्ति तदेव किम् उच्यते, मेघदूतम् इति उच्यते। अत्र मेघदूतं भागद्वयं भवति, एकम् अस्ति पूर्वमेघ, अन्यम् एकं भवति उत्तरमेघ इति। सम्प्रति वयं पूर्वमेघस्य प्रथमश्लोकं चर्चां कृतवन्तः, द्वितीयश्लोकम् अद्य पश्यामः एव। मेघदूतं किं भवति, ये खलु अस्माकं शिक्षकपात्रतापरीक्षानिमित्तं सिद्धतां कुर्वन्ति ते भवन्तु, अथवा शिक्षाशास्त्री प्रवेशपरीक्षार्थं ये सिद्धता कुर्वन्ति तेषां कृते भवतु, प्रायतः सर्वेषां कृते मेघदूतात् एकम् अत्यन्तं महत्त्वपूर्णं भागं भवति। एतस्मात् सन्दर्भात् एव प्रश्नः एकम् अथवा द्वयं तु निश्चयेन आगच्छति। अतः सम्पूर्णं मेघदूतं वयं एकमासाभ्यन्तरे समाप्तं कुर्मः इति चिन्तनम् अस्ति। प्रतिदिनम् एकमेकं श्लोकमपि पश्यामः चेत् पूर्वमेघस्य समाप्तिनिमित्तं किं न्यूनातिन्यूनं मासद्वयम् आवश्यकम् अस्ति। प्रयासं कुर्मः एकमासाभ्यन्तरे समापयामः इति। ये खलु ब्रह्मपुरे निवसन्ति ते तु आफ्लैन् द्वारा पठितुम् अर्हन्ति, ये खलु आन्लैन् मध्ये आफ्लैन् द्वारा पठितुं न अर्हन्ति ते अत्र एकमेकं श्लोकम् अभ्यासं कर्तुं शक्नुवन्ति एव। यदि भवन्तः नूतनाः सन्ति तर्हि एव चैनल सब्स्क्राइब कुर्वन्तु। यदि संस्कृतनियुक्तिसम्पर्के सूचनाः प्राप्तुम् इच्छन्ति तर्हि इन्स्टाग्राम द्वारा अपि अन्वेषणं कुर्वन्तु, अनुसरणं कुर्वन्तु। PDF आदिकं प्राप्तुं भवन्तः टेलिग्राम मध्ये तु प्रविशन्तु एव। अस्तु, आरम्भं कुर्मः। एतावत् वयं प्रथमश्लोकं दृष्टवन्तः, मेघदूतस्य कथावस्तुमपि आलोचनां कृतवन्तः। अत्र मेघदूतस्य द्वितीयं श्लोकं पश्यामः एव। मेघदूतस्य द्वितीयश्लोके किं वदति, यख्य मेघं यदा पश्यति तस्मिन् समये मेघस्य स्थितिः का आसीत् तदेव अत्र वर्णितः अस्ति एव। प्रथमश्लोके वयं चर्चां कृतवन्तः यक्षस्य रामगिरिपर्वते निवासविषये। अत्र यक्षस्य मेघदर्शनविषये वर्णनम् अस्ति एव। किं वदति, अहं श्लोकस्य गानं करोमि, यद्यपि मम श्रोरः सम्यक् नास्ति तथापि गानं करोमि, भवन्तः अपि अनुगानं कुर्वन्तु एव। तस्मिन् आद्रौ कतिचिदबला विप्रयुक्ता सकामी नीत्वा मासान् कनकबलय भ्रांसरिक्त प्रकोष्ठ आषाढस्य प्रथमदिवसे मेघम् आश्लिष्टं साधु बप्रक्रीडा परिणतगज प्रेक्षणीयं ददर्श। ये खलु सन्धियुक्तशब्दान् पठितुं न शक्नुवन्ति तेषां कृते पदच्छेदयुक्तः अत्र अस्ति, ते अत्र पदच्छेदयुक्तः अस्ति, एतत् दृष्ट्वा पठितुम् अर्हन्ति। तस्मिन् अद्रौ कतिचित् अबला विप्रयुक्तसकामी। अत्र स्वरः भवति, अत्र छन्दः भवति मन्दाक्रान्तछन्दः। मन्दाक्रान्तछन्दसि कः नियमः अस्ति, प्रथमचतुर्थपदे अनन्तरं षष्ठपदे अनन्तरम् अवशिष्टसप्तमपदे एव पदच्छेदः भवति एव। तद्वदेव नीत्वा मासान् कनकवलय भ्रंशरिक्तप्रकोष्ठ एकः एव शब्दः अस्ति। आषाढस्य प्रथमदिवसे एकः शब्दः अस्ति। मेघम् आश्लिष्टं शानु वप्रक्रीडा परिणतगज प्रेक्षणीयं ददर्श। एते सर्वे भिन्नभिन्नशब्दाः सन्ति। यदा शब्दपदच्छेदः भवति तस्मिन् समये अत्यन्तं सरलं भवति एव, शब्दानां ज्ञानं, तस्य अर्थमपि स्वयम् एव आगच्छति। पुनरेकवारं पठामि। अत्र मन्दाक्रान्तछन्दसि विरचितमस्ति, अतः अत्र पदसङ्ख्या भवति 17 एव। क्षम्यताम्, अत्र पदसङ्ख्या भवति एव 17। क्षणमेकं, अत्र पदसङ्ख्या अस्ति 17 एव। पद इत्युक्ते वर्णानां संख्या, पदम् इत्युक्ते वर्णानां संख्या अस्ति 17 एव। प्रथमचतुर्थवर्णे एव यत्पातः भवति इत्युक्ते अत्र विरामः किञ्चित् नेतव्यम्। अनन्तरं षष्ठपदे पुनश्च अवशिष्ट इत्युक्ते सप्तमपदे एव विरामः नेतव्यः एव। पश्यन्तु कथं भवति, एकवारं पुनश्च गानं करोमि, भवन्तः अपि अनुगानं कुर्वन्तु। तस्मिन् आद्रौ कतिचिदबला विप्रयुक्ता सकामी नीत्वा मासान् कनकबलय भ्रंसरिक्त प्रकोष्ठ आषाढस्य प्रथमदिवसे
मेघम् आश्लिष्टं सानो वप्रक्रीडा परिणतगज प्रेक्षणीयं ददर्श। अत्र किं वदति पश्यन्तु, प्रारम्भिकसमये क्रियापदम् अत्र किमस्ति पश्यतु, क्रियापदं भवति अत्र ददर्श। ददर्श दृष्टवान्, कः दृष्टवान्? सकामी। सकामी सकामी इत्युक्ते यक्षः ददर्श। सः ददर्श, सः कः? सः यक्षः। यक्षः ददर्श, किं ददर्श? न मेघं ददर्श। अवगच्छन्ति एव? सः कामी। कामी इत्युक्ते कामनयुक्तः पुरुषः यः, स एव भवति कामी। यः कामनयुक्तपुरुषः, यक्षः तस्मिन् स्थाने कामनयुक्तपुरुषः अस्ति, स्वपत्नीतः एव विच्छेदितः अस्ति, विच्छेदः अस्ति, विरहः अस्ति, अतः सः पत्नीविरहकारणात् सः कामनयुक्तः अस्ति। नूतनरूपेण विवाहः भवत्येव, विवाहात् परं सख्यते विच्छेदः अस्ति, अतः सः विरहयुक्तः अस्ति, कामनायुक्तः अस्ति। कामनयुक्तः कः अस्ति? यक्षः अस्ति। केचन अपि इदानीमपि समाजे कामनयुक्ताः भवन्ति। नूतनरूपेण यदि प्रेम कुर्वन्ति चेत् रात्रिपर्यन्तं तेषां वार्तालापः चलति एव, कामनयुक्तः भवति। इतोपि केचन कामनयुक्ताः भवन्ति। इदानीम् एका क्रीडा अस्ति, मोबैल् मध्ये क्रीडन्ति, पब्जि इति एका अस्ति, अन्या एका क्रीडा अस्ति फ्री फैर् इति। बालाः तां क्रीडां यदा क्रीडन्ति तस्मिन् समये ते सर्वमेव विस्मरन्ति, समीपे कः अस्ति, गृहे अस्ति अथवा नास्ति कोऽपि, सम्पूर्ण तस्मिन् क्रीडायाम् एव लग्नाः भवन्ति। तस्मिन् समये अन्येषां वार्ताम् अपि न शृण्वन्ति। अतः वदति न सः कामीः, स कामी इत्युक्ते यक्षः मेघं ददर्श, यतोहि पत्नीविरहात् एव सः विच्छेदितः अस्ति, अतः सः कामनापुरुषः यक्षः मेघं ददर्श। प्रारम्भिकसमये क्रियापदं पश्यतु, अनन्तरं वाक्यस्य रचनार्थं प्रयासं कुर्वन्तु। क्रियापदं यदि आगच्छति चेत् अनन्तरं कर्तापदं स्वयमेव आगच्छति। कर्तृपदमत्र भवति सः, अनन्तरम् अस्ति कामी। पुनश्च वदति कं ददर्श? न मेघं ददर्श, कर्मपदमस्ति, मेघं ददर्श। पुनः प्रश्नं करोति कश्चन, कदा ददर्श? न आषाढस्य प्रथमदिवसे। कदा ददर्श? न आषाढस्य प्रथमदिवसे। आषाढमासस्य प्रथमदिवसे मेघं सः कामी पुरुषः, सः कामी यक्षः मेघं ददर्श। आषाढ इत्युक्ते भवन्तः पश्यन्तु, यथा आङ्ग्लभाषायाम् एव मासानि सन्ति, मासाः सन्ति, तद्वदेव अस्माकं हिन्दुधर्मे अपि सनातनधर्मे अपि किम् अस्ति, मासानां नाम भिन्नं भवति एव, ऋतु अनुसारम् एव एतेषां मासः भवति। वैशाख, ज्येष्ठ, आषाढ, श्रावण, आश्विन, कार्तिक, मार्गशीर, एवं प्रकारेण गच्छति एव। अतः आषाढमासस्य प्रथमदिवसे, आषाढात् पूर्वं किं भवति? वैशाख, ज्येष्ठ ग्रीष्म ऋतुः भवति। ग्रीष्म ऋतुः परमेव साक्षात् आगच्छति आषाढमासः। आषाढमासः इत्युक्ते वर्षा ऋतुः भवति, वृष्ट्याः आरम्भमासः भवति एव। अतः आषाढमासस्य प्रथमदिवसे, प्रथमदिने एव यक्षः मेघं पश्यति। इत्युक्ते ग्रीष्मकालः गच्छति, प्रायः जनाः चिन्तयन्ति अस्माकमपि ग्रीष्म अवकाशः भवति। ग्रीष्म अवकाशस्य समाप्तिः कदा भवति? रजसङ्क्रान्तेः परं, तस्मिन् समये एव आषाढमासस्य आरम्भः भवति। अतः वदति सः कामी पुरुषः आषाढमासस्य प्रथमदिवसे मेघं ददर्श। ददर्श इत्युक्ते दृष्टवान्। अग्रे पुनः पृच्छति, कुत्र ददर्श? आषाढस्य प्रथमदिवसे ददर्श एव, चिन्ता नास्ति। कदा ददर्श? आषाढमासस्य प्रथमदिवसे। किन्तु कुत्र ददर्श? नात्र वदति तस्मिन् अद्रौ, तस्मिन् अद्रौ, तस्मिन् अद्रौ। तस्मिन् अद्रौ इत्युक्ते रामगिरिपर्वते एव। अद्रौ, अद्रि शब्दः अत्र अस्ति, एतदेकं किञ्चित् स्मरणे स्थापयन्तु। अद्रौ यत् पदमस्ति तद् भवति अद्रि इति शब्दः अस्ति, पुल्लिङ्गान्त अद्रि इति अस्ति, तस्य सप्तमी एकवचने भवति अद्रौ इति। यथा मुनि, मुनौ, तद्वदेव अद्रि, अद्रौ। तस्मिन् अद्रौ, तस्मिन् पर्वते, कस्मिन् पर्वते? न रामगिरिपर्वते, यतोहि तस्य निवासः आसीत् रामगिरिपर्वते एव। अतः स वदति रामगिरिपर्वते तस्मिन् अद्रौ सः कामी पुरुषः, सः कामी यक्षः आषाढमासस्य प्रथमदिवसे मेघं ददर्श। एतावत् स्पष्टः भवति एव।
कीदृशपुरुषः न स कामी पुरुषः आसीत्। पुनः पृच्छति कदा ददर्श, आषाढमासस्य प्रथमदिवसे ददर्श। कं ददर्श, मेघं ददर्श। कुत्र ददर्श, न तस्मिन् आद्रौ, तस्मिन् आद्रौ, तस्मिन् आद्रौ नास्ति, आद्रौ, तस्मिन् आद्रौ, तस्मिन् इत्युक्ते तस्मिन् पर्वते, रामगिरिपर्वते मेघं ददर्श। मेघं पश्यति, कः पश्यति, सः कामी पुरुषः यक्षः पश्यति। इदानीम् एतत् सर्वं निर्वापयामः, किञ्चित् पुनः एकवारं पश्यामः। किं वदति, सः कामी पुरुषः, स कामी पुरुषः कीदृशः अस्ति। यक्षस्य स्थितिविषये इदानीं वदति, यक्षस्य स्थितिः वदति अत्र अबलविप्रयुक्तः। यक्ष किम् अस्ति, यक्षस्य स्थितिः अबलविप्रयुक्तः। अबल इत्युक्ते दुर्बलः अस्ति। नारीणां कृते एकः शब्दः अस्ति एव अबला, अबला इत्युक्ते दुर्बला। तद्वदेव इदानीं यक्ष अपि किम् अस्ति, दुर्बला अस्ति, दुर्बला अभवत्। किमर्थं दुर्बलः अभवत्, न पत्नी विरहयुक्ता अस्ति। नूतनरूपेण विवाहः अभवत् एव, विवाहात् परमेव तस्य अनुक्षणमेव तस्य विच्छेदः भवति। विच्छेदकारणात् सः एव किम् अस्ति, इदानीं विरहयुक्तः अस्ति, अतः सः दुर्बलः अभवत् एव। यथा इदानीं पश्यन्तु, भवन्तः अपि चिन्तयन्तु, यदि गृहात् यदि भवन्तः किञ्चित् बहिः भवन्ति, गृहजनाः यत्र भवन्ति तत्र न स्थित्वा किञ्चित् बहिः तिष्ठन्ति, यथा नूतनरूपेण ये खलु सेनावाहिनीमध्ये प्रवेशं कुर्वन्ति, तेषां स्थितिः कीदृशी अस्ति। अथवा कश्चन एव प्रेम करोति, प्रेमात् परमेव अनुक्षणं विच्छेदः भवति, तस्मिन् समये तस्य स्थितिः कीदृशी भवति, सः सर्वदा एव तां स्मरति उपविश्य एव। तथैव यक्षस्य स्थितिः अस्ति। पुनश्च अग्रे इतोपि भवन्तः पश्यन्तु, यदा राधाकृष्णयोः विच्छेदः भवति, तस्मिन् समये राधायाः स्थितिः कीदृशी अस्ति, तदेव भवति, सा अत्यन्तं दुर्बला भवति। तद्वदेव अत्रापि यक्षः यतोहि स्वपत्नीतः विच्छेदितः अस्ति, अतः सः किम् अभवत् एव, अबलविप्रयुक्तः, अत्यन्तं दुर्बलः अभवत् एव यक्षः। इतोपि अत्र वदति, यक्षस्य एव स्थितिविषये वदति, कनकवलय भ्रांसरिक्त प्रकोष्ठ। द्वितीयपङ्क्तिमध्ये अस्ति, किं वदति, कनकवलय, कनक इत्युक्ते भवति स्वर्णः, कनक इत्युक्ते भवन्तः अवगच्छन्ति स्वर्णः भवति। बलय, बलय इत्युक्ते एतादृशम् एकं गोलाकारमेव अस्ति एव, चिन्तयन्तु एव, बलय इति भवति गोलाकार स्वर्णेन निर्मित बलयः। बलय इत्युक्ते कङ्कणं। बालिकाः यथा कङ्कणं परिधानं कुर्वन्ति तद्वदेव बालकाः न धारणं कुर्वन्ति, तेषां कृते इदानीं किं तद् भेस्लेट् एव भवति एव। यदि बालिका धारणं करोति चेत् तत् कङ्कणं भवति, किन्तु बालकः धारणं करोति चेत् तत् किं भवति, भेस्लेट् इति भवति, अथवा बळा इति मातृभाषया वदन्ति, तदेव धारणं कुर्वन्ति। अतः किं भवति, यक्षः तादृशमेकं यत् हस्ते आसीत् तस्य, तदपि भ्रंशः रिक्तः प्रकोष्ठः। तत् कुत्र आसीत्, कनकवलयः न, मणिबन्धे प्रकोष्ठः आसीत्। प्रकोष्ठ इत्युक्ते मणिबन्धः हस्ते आसीत् तस्य। तद् किं भवति, स्वयमेव पतति। स एतावत् दुर्बलः अभवत्, यस्मात् कारणात् किं भवति, तस्य हस्ते यद् किम् आसीत्, कनकवलयः आसीत्, तत् कनकवलयः स्वयमेव पतति। यदा सः हस्तम् अधो करोति तस्मिन् समये स्वयमेव तदेव कनकवलयः पतति। अवगच्छन्ति एव। यक्षस्य स्थितिविषये वदति, यक्ष कीदृशः अस्ति, यक्षस्य स्थितिः कीदृशी अस्ति। यक्षः कामनयुक्तः पुरुषः अस्ति, यक्षः अबलविप्रयुक्तः अस्ति। पुनश्च यक्षः कनकवलय भ्रंशरिक्त प्रकोष्ठः अपि अस्ति, तस्य हस्ते यत् कङ्कणः अस्ति तद् कङ्कणः अपि स्वयमेव पतति। अत्र कालिदासः दर्शयितुम् इच्छति, नाम कियत् सः यक्षः दुर्बलः अस्ति, विरहः कियत् कष्टदायकम् अस्ति, एतत् सर्वं सः तत्र दर्शयति एव। अग्रे पश्यन्तु, एतावत् ज्ञातवन्तः एव कीदृशयक्षः, अबलाविप्रयुक्तः यक्षः, कनकवलय भ्रंशरिक्त प्रकोष्ठयुक्तः यक्षः। तस्मिन् अद्रौ आषाढस्य प्रथमदिवसे मेघं ददर्श। अत्र पुनः आगच्छन्तु, मेघं कुत्र आसीत्, न तस्मिन् पर्वते आसीत्। पर्वते कुत्र आसीत्, मेघं कुत्र आसीत् इत्युक्ते मेघं तस्मिन् अद्रौ आसीत् एव, अत्र संशयः नास्ति एव। तत्रैव आषाढस्य प्रथमदिवसे एव तस्मिन् रामगिरिपर्वते मेघः आसीत्, किन्तु पर्वतस्य कुत्र आसीत्, अत्र वदति आश्लिष्टं सानु इत्युक्ते पर्वतस्य उपरि भागे, पर्वतस्य एकस्मिन् कोणे एव आसीत्। पश्यन्तु, अहमत्र दर्शयामि चित्रमाध्यमेन, भवन्तः सरलेन ज्ञातुं शक्नुवन्ति एव। पश्यन्तु, एतत् किम् अस्ति, एकं पर्वतः अस्ति इति चिन्तयन्तु। पर्वतस्य मेघं कुत्र भवति, अत्र अधोभागे भवति वा, अधोभागे भवति न, मध्ये अपि न भवति। कुत्र भवति, अत्रैव भवति मेघः एव। कुत्र, अत्र उपरि भागे मेघं भवति। एतदेव किम् अस्ति, आश्लिष्टं सानु। सानु इत्युक्ते पर्वतस्य उपरि भागे, उपरि स्थाने कः अस्ति, मेघः अस्ति। एकवारं पुनः पश्यन्तु,
मेघः कुत्र अस्ति? तस्मिन् अद्रौ रामगिरिपर्वतस्य उपरि भागे कोणे एव आश्लिष्टं सानु एव मेघः अस्ति। मेघस्य अत्र विशेषतां दर्शयति। मेघः कीदृशमेघः आसीत्? बप्रक्रीडा परिणतगज, बप्रक्रीडा कुर्वन्, यदा कश्चन गजः यथा बप्रक्रीडां करोति तद्वदेव यथा एक गज परिणत अवस्थायाम् आगच्छति, तस्मिन् समये सः गज यथा बप्रक्रीडां करोति तद्वदेव सः मेघः तत्र आसीत्। यत् प्रेक्षणीयम् इत्युक्ते दर्शनयोग्यः अपि आसीत्। एकवारं पुनः अवगच्छन्तु, सम्यक् रूपेण वदामि। बप्रक्रीडा इत्युक्ते किम् अस्ति? एकवारम् एतस्य अर्थम् अवगच्छन्तु। यदा किं भवति, यस्मिन् समये भवन्तः वृषभं जानन्ति एव। वृषभः किं भवति? यदा किञ्चित् तस्य सविधे यौवनावस्थाम् आगच्छति, यदा किञ्चित् मदयुक्तः भवति, तस्मिन् समये सः किं करोति? यत्र सिकतः भवन्ति इत्युक्ते बाल्यगदा यत्र भवति तत्र गत्वा सः किं करोति? स्वस्य सिंहेन तेषां क्षेपणं करोति। अन्यथा कुत्रचित् भीतिः अस्ति इत्युक्ते तत्रापि गत्वा किं करोति? तत्रापि गत्वा स्वस्य सिंहेन तस्य क्षेपणं करिष्यति इति चिन्तयति, स्वस्य बलस्य दर्शनं करोति। तद्वदेव वने अपि किं भवति? ये गजः भवन्ति ते गजः किं कुर्वन्ति? वनमध्ये तु बाल्यगदा न आगमिष्यति एव, अतः तस्मिन् स्थाने गजः किं कुर्वन्ति? यदा यौवनावस्थाम् आगच्छन्ति, किञ्चित् मदयुक्ताः भवन्ति, तस्मिन् समये ते ये पर्वतस्य शिलाखण्डाः भवन्ति तानेव अधः खेपितुम् एव प्रयासं कुर्वन्ति, अथवा पर्वतमेव किञ्चित् पृष्ठे नेष्यामि इति चिन्तयन्ति। अर्थात् पर्वतेन सति क्रीडन्ति एव। स्वस्य शुण्डेन अथवा मस्तकेन पर्वतस्य कमपि पस्तरखण्डं भवतु अथवा सम्पूर्णं पर्वतमेव स्वस्य मस्तकेन अथवा सिंहेन एव किञ्चित् पृष्ठे नेतुमेव प्रयासं कुर्वन्ति एव। अतः किं वदति? बप्रक्रीडा परिणतगज। एतादृशमस्ति यत् गजः अस्ति, सः गजः बप्रक्रीडा कुर्वन् अस्ति। परिणतगज यथा बप्रक्रीडां करोति तद्वदेव दृश्यते इति वदति एव। यत् प्रेक्षणीयमिति दर्शनयोग्यः अस्ति। यदा वृषभः तथैव करोति अथवा गजः पर्वते तथैव करोति, तस्मिन् समये तत्सर्वं दर्शनयोग्यः अस्ति। यत् वयं जानीमः एव, पर्वतं कोऽपि किञ्चित् क्षणमपि किञ्चित् अंशः अपि अग्रे अथवा पृष्ठे नेतुं न समर्थः अस्ति, तथापि गजः तत्र किं करोति? स्वस्य मस्तकेन स्वस्य शुण्डेन एकमेकं पस्तरखण्डं क्षिपति एव पर्वतं पृष्ठे नेतुं प्रयासं करोति। यद् दर्शनयोग्यः अस्ति, यद् भवति गजस्य एव क्रीडा अस्ति एव, तत्सर्वं दर्शनयोग्यः अस्ति। अवगतवन्तः एव। मेघः किं कीदृशं मेघं? बप्रक्रीडा परिणतगज प्रेक्षणीयं ददर्श। बप्रक्रीडा कुर्वन् कश्चन मेघं, बप्रक्रीडा कुर्वन् कश्चन गजं यद् दर्शनयोग्यः अस्ति तमेव मेघमेव यक्षः ददर्श। अग्रे पुनः अस्ति, एतावत् ज्ञातवन्तः एव। पुनरेकवारं पश्यामः एव। स कामी अबलविप्रयुक्तः भ्रंशरिक्त कनकवलयभ्रंशरिक्त प्रकोष्ठः तस्मिन् अद्रौ आषाढस्य प्रथमदिवसे मेघम् आश्लिष्टं सानुं ददर्श। स मेघः कीदृशः आसीत्? बप्रक्रीडा परिणतगज एव आसीत्। बप्रक्रीडा कुर्वन् परिणतगज एव आसीत्, गजसदृश आसीत् एव। इदानीम् अग्रे वदति, कतिचित् नीत्वा मासान्, कतिचित् कानिचन मासान् नीत्वा। तत्र सः स्थित्वा किं भवति? कानिचन मासान् व्यतीतानि। कति मासानि इत्युक्ते अत्र भवति 8 मासानि। यदा भवन्तः उत्तरमेकं पठन्ति तस्मिन् समये तत्र उल्लिखितः अस्ति। इदानीम् 8 मासानि व्यतीतानि, इतोपि मासचतुष्टयम् अस्ति इति। अर्थात् भवन्तः चिन्तयन्तु, इदानीम् 8 मासान् तत्र व्यतीतम्। 8 मासात् परमेव तत्र अष्टममासे एव सः आषाढस्य प्रथमदिवसे एव सः पश्यति 8 मासानि व्यतीतानि, इतोपि मासचतुष्टयमेव अवशिष्टमस्ति। अतः कतिचित् मासान्, कानिचन मासान् नीत्वा इत्युक्ते व्यतीतं, कानिचन मासान् व्यतीतं। तस्मिन् समये एव सः कामी पुरुषः आषाढस्य प्रथमदिवसे तस्मिन् अद्रौ किं करोति? मेघं ददर्श। अन्य सर्वम् एतदेव वाक्यमस्ति। अन्य सर्वं बप्रक्रीडा परिणतगज प्रेक्षणीयम् एतदस्ति एव मेघस्य एव विशेषणपदम्। अन्यम् अबलविप्रयुक्त कनकवलयभ्रंशरिक्त प्रकोष्ठः भवति यक्षस्य एव
विशेषणपदमेव भवत्येव। ज्ञातवन्तः एव, एकवारं पुनः अर्थं वदामि, सम्यक् रूपेण पश्यन्तु, अर्थमपि अवगच्छन्तु। सकामी पुरुषः सकामी यक्षः अबलविप्रयुक्तः आसीत्, कनकवलयभ्रंशरिक्तप्रकोष्ठः आसीत्। आषाढस्य प्रथमदिवसे सकामी, सम्यक् रूपेण पश्यन्तु एकवारं, सः कामी इत्युक्ते यक्षः आषाढस्य प्रथमदिवसे, आषाढमासस्य प्रथमदिने मेघं तस्मिन् आद्रौ इत्युक्ते तस्मिन् इत्युक्ते आद्रौ इत्युक्ते पर्वते, रामगिरिपर्वते मेघं ददर्श, मेघं पश्यति अथवा दृष्टवान्। एतदेव मुख्यं वाक्यमस्ति। अन्य सर्वे एव किं सन्ति एव यक्षस्य विशेषणपदानि भवन्ति। अबलविप्रयुक्तः, कनकवलयभ्रंशरिक्तप्रकोष्ठः, एतत् यक्षस्य विशेषणपदम् अस्ति। तद्वदेव आश्लिष्टं सानु पर्वतस्य उपरि भागे आसीत्। मेघं कीदृशम् आसीत्? वप्रक्रीडा परिणतगजसदृशम् आसीत्, यत् दर्शनयोग्य आसीत्। कति मासानि व्यतीतानि? कति मासान् व्यतीतम् इत्युक्ते कतिचित् इत्युक्ते 8 मासान् व्यतीतमेव। इदानीं व्याकरणसम्पर्कीय केचन अंशाः सन्ति, एकवारं पश्यन्तु। सन्धिविच्छेदः अस्ति, तस्मिन् युक्त अद्रौ, पुनः अस्ति एव कतिचित् युक्त अबला, मेघं युक्त आश्लिष्टं सानु। अग्रे पश्यामः, परवर्ती अस्ति एव केचन कष्टशब्दानाम् अर्थं भवति। अद्रौ इत्युक्ते पर्वते, अबलविप्रयुक्त कान्तविरहयुक्तः, कनकवलय इत्युक्ते स्वर्णकङ्कणः, भ्रंशरिक्तप्रकोष्ठ इत्युक्ते शून्यमणिबन्धः, आश्लिष्टं सानु इत्युक्ते पर्वतस्य उपरि भागे, पर्वतस्य कोणे आक्रान्तकूटं तदर्श इत्युक्ते दृष्टवान् एव। साम्प्रतिकसमये केचन प्रश्नाः सन्ति, एकवारं प्रश्नानाम् उत्तराणि अपि वदन्तु एव। कः ददर्श? यक्षः, सकामी यक्षः ददर्श। प्रश्नस्य उत्तराणि वदन्तु। कः ददर्श? कः दृष्टवान् मेघम् इत्युक्ते सः कामी यक्षः ददर्श। कदा ददर्श? आषाढस्य प्रथमदिवसे ददर्श। आषाढमासस्य प्रथमदिवसे सकामी पुरुषः यक्षः मेघं ददर्श। परवर्ती प्रश्नः अस्ति, कं ददर्श? मेघं ददर्श। परवर्ती प्रश्नः अस्ति, कुत्र ददर्श? न तस्मिन् अद्रौ, तस्मिन् अद्रौ इत्युक्ते रामगिरि अद्रौ, रामगिरिपर्वते सकामी यक्षः आषाढस्य प्रथमदिवसे मेघं ददर्श। परवर्ती समये अस्ति, कीदृशः यक्षः? यक्षस्य विशेषण उत्तराणि पृच्छति, वदति अत्र भवति सः कामी अबलाविप्रयुक्तः, क्षम्यताम्, अबलाविप्रयुक्तः कनकवलयभ्रंशरिक्तप्रकोष्ठः यक्षः आसीत्। कीदृशः यक्षः? यः खलु अबलाविप्रयुक्तः अस्ति, पुनश्च भ्रंशरिक्तप्रकोष्ठः अस्ति, कनकवलयभ्रंशरिक्तप्रकोष्ठः युक्तः यक्षः एव मेघं ददर्श। कस्मात् प्रकोष्ठः रिक्तः? हस्तकेन कस्मात् रिक्तः अभवत्? न कनकवलयात् एव प्रकोष्ठः रिक्तः अभवत्। परवर्ती प्रश्नः अस्ति, कति मासान् व्यतीतम् इत्युक्ते 8 मासान् व्यतीतान् एव। मेघः कुत्र आसीत्? मेघः तस्मिन् अद्रौ आश्लिष्टं सानु इत्युक्ते तस्मिन् अद्रौ इत्युक्ते तस्मिन् पर्वते, रामगिरिपर्वते, आश्लिष्टं सानु इत्युक्ते पर्वतस्य उपरि भागे आसीत् एव। यक्षः मेघं किं कुर्वन् ददर्श? यक्षः मेघं परिणतगज वप्रक्रीडा कुर्वन् ददर्श। एतावदेव केचन प्रश्नानामेव नाम लघुरूपेण उत्तरमासीत्। सम्पूर्णश्लोकस्य भावार्थम् एकवारं पुनश्च पश्यन्तु। कश्चन कामनयुक्तः यक्षः यः रामगिरिपर्वते निवसति, सः आषाढमासस्य प्रथमदिवसे रामगिरिपर्वतस्य उपरि भागे कोणे वप्रक्रीडा कुर्वन् परिणतगजसदृशं मेघं ददर्श। तस्मिन् समये यक्षस्य स्थितिः भवति, सः कनकवलयभ्रंशरिक्तप्रकोष्ठः अबलविप्रयुक्तः आसीत्। एतावत् मध्ये तस्य 8 मासान् अपि व्यतीतमेव। मित्राणि, सत्रं कथमासीत्, कीदृशं सत्रमासीत्, अवश्यमेकवारं स्वस्य मतं प्रकाशयन्तु। इतोपि भवन्तः किं किम् इच्छन्ति तदपि सूचयन्तु, किंवा एतस्य सत्रस्य मातृभाषा अनुवादम् इच्छन्ति वा तदपि सूचयन्तु। मिलामः मित्राणि आगामि सत्रे, तावत्पर्यन्तं विरमामि। जयतु भारतं, वन्दे संस्कृतं, वन्दे मातरम्। धन्यवादः।